देवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं शिरसा नमामि नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधगं देववरं नमामि नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनान इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि नमामि शम्भुं पुरुषं पुराण नमामि शरणं गमपारवाम नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणन्त नमामि रोगापहरं नमामि नमामि कल्याणं चिन्तरूप नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं त नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं त नमामि नित्यं शरमक्षरं त नमामि चिद्रूप हर हर महादेव नमः शिवाय शिव शिव शम्भो त्रिपुरान्तकाय डमरुनिनादः कालविनाशकः भवभयभञ्जन नटराजाय नमः हर महादेव वेत्काम्बोजयामि जगदीश्वरे प्रसीद तुलसीं हेमरूपां च रत्नरूपां च मञ्जरीं मोक्षप्रदातुभ्यम् अर्पयामि हरि तानि नामानि गौणानि विख्यातानि महात्मनः परिगीतानि तानि वक्ष्यामि भूतये ॐ नमो भगवते वासुदेवाय ॐ विश्वं विष्णुर्षट्कारो भूतभव्यभूतप्रभुः भूतभूतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः श्रीमान् केशव पुरुषोत्तमस्वस्ताये आत्मदानि प्रजातानि पशुतानि लोकजन्यभयतनिः अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्मात् दत्त जयकानाकाळ प्रभु